मदनातुरचेतसोन्वहं भवदङ्घ्रित्वयदास्य काम्यया यमुनातटसीं निसैकतीं तरलाक्षो गिरिजां समाचिचन् तव नाम कथारताः समं सुदृशप्रातरुभागता नदीम् उपहारशतैरपूजयन् दयितो नन्दसुतो भवेदिति इति मासमुपाहितव्रताः तरलाक्षीरभिवीक्ष्यता भवान् करुणामृदुलो नदीतटं समयासीत्तदनुग्रहेच्छया नियमावसितौ निजाम्बरं तटसीमन्यवमुच्यतास्तदा यमुना जलकेलनाकुलाः पुरतस्त्वामवलोक्य लज्जिताः त्रपयानमिताननास्वतो वनिदा स्वम्बरजालमन्तिके निहितं परिगृह्य भूरुहो विडपं त्वं तरसाधिरूढवान् इह तावदुपेत्य नीयतां वसनं वस्सुदृशो यथायतम् इति नर्ममृदुस्मिते त्वयि ब्रुवदिव्यामुमुखे वधूजनैः अयि जीवचिरं किशोरनः तव दासीरवशीकरोषि किं प्रदिसाम्बरमम्बुजेक्षणेति उदितस्त्वं स्मितमेव दत्तवान् अधिरुह्य तटं कृताञ्जलिः परिशुद्धा स्वगति निरीक्ष्यताः वसनान्यखिलान्यनुग्रहं पुनरेवं गिरमप्यदामुदा विदितं ननु वो मनीषितं वदितारस्त्विह योग्यमुत्तरं यमुनापुलिने सचन्द्रिकाः क्षणदा इत्यबलास्त्वमूचिवान् उपकर्ण्य भवन्मुखच्युतं मधुनिष्यन्दिवचो मृगीदृशः प्रणयादैवीक्ष्य वीक्ष्यते वदनाब्जं शनकै गृहं गताः इति नन्वनुगृह्य वल्लवीः विपिनान्तेषु पुरेव सञ्चरन् करुणाशिशिरो हरे हर त्वरया मे सकलामयावलिं सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गो